ओं नमः भगवते रुद्राय ओं नमस्ते रुद्रमन्यवतैषवे नमः नमस्ते अस्तजन्वने बाहुभ्यामतते नमः या तैष शिवतमा शिवं बभूवते धनुः शिवाजरव्या या तवतया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवासिन्दमया गिरिशन्ताभिचाकसीः यामिषुङ्गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरमाहिगं से पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यदा नः सर्वमिज्जगदयक्ष्मगो सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहेगुश्च सर्वाञ्जम्भयन् सर्वास्तयासु धान्यः असौ यस्ताम्रो अरुणभुत बभ्रस्व मङ्गलः ये जेमागुं रुद्राभितो दीक्षश्रुता सहस्रतो वैशाखुं एषयीमहे असौ यावसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चधन्वनस्वमुभयोरार्त्रियोर्जियां याश्च ते हस्तैषवः पराता भगवो वप अनुस्तकं सहस्राक्षसिते शुधे निशीर्यशिल्यानां मुखा शिवो नः सुमना भव विद्यन्दनकपर्दिना विशल्या बाणवाकुम्मुटः अनेसन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्वायुधाय नाटटाय दृष्टवे उभाभ्यामतते नमः बाहुभ्यां तव धन्वरे परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अध्वाय इषुधिस्तवारे अस्मन्निधे हितं नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पतीन् पतये नमो नमः बबुलशाय विव्याजने नानां पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो रुद्राय तथाविदे क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षा पतये नमो नमः मन्त्रिणे वाणिज्याय कक्षानां पतये नमो नमः भवन्तये वारिवस्कृतायौषधि पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिनैषु धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायोनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागुं सद्भ्यामुष्टतां पतये नमो नमः सिमद्भ्यो नक्तञ्जरद्भ्य प्रकृन्दानां पतये नमो नमः उष्णीषिने गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्तृगुं हतिभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षेत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो
निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमः मृगयेभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च सिपिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वरिषीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पौर्वजाय च परजाय च नमः मध्यमाय च अपगल्भाय च नमः जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमः वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुषेनाय चासुरधाय च नमः सूराय च अवभिन्दते च नमः वर्मिणे च वरूधिने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूज्याय च सरस्याय च नमो नाद्याय च वैजन्ताय च नमः कूप्याय च भट्याय च नमः वर्षाय च नमः मेघ्याय च विद्युत्याय च ईध्रियाय च तप्याय च नमः वाट्याय च रेष्म्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च आनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीथ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः चालाद्याय च नमः शिष्प्याय च भेन्याय च नमः शिखत्याय च प्रवाह्याय च नमः इरिन्याय च प्रपथ्याय च नमः किगंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च अय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च पगुरमाणाय च विघ्रते च नमः खिरते च प्रक्षिरते च नमः वक्किरिकेभ्यो देवानागो हृदयेभ्यो नमः विक्षेणकेभ्यो नमः विजिन्वत्केभ्यो नमः निरहतेभ्यो नमः मीवत्केभ्यः द्रापे अंधस्पते दरिद्र नीललोहित येषां पुरुषाणां येषां पशूनां भेर्मा रोमो येषां किञ्चनाममतो याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नस्य वसद्व्यपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रातनामयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायजे पिता तदस्याम तव रुद्रप्रणीतो मानो महान्तमतमानो अर्भकं मानमुक्षिन्तमहमानमुक्षितम् मानवदे पितरं मातरं प्रिया मानस्तनुवा रुद्ररीरिषः मानस्त्वकेतन ये मान आयुष्मानो घोषमानो अश्वेषरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्पन्दो नमसा विधेमते
आरात्ते गोघ्रवटपोरुषग्ने क्षयद्वीराय सम्नमस्मेते अस्तु रक्षा च नो अधिचदेव ब्रोह्यधा च नः शर्म यच्छद्विवरः स्तुहि श्रुतङ्गर्तसदयवानं मृगन्न भीममुपहत्नमुग्रं मृडाजिरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्दुसेनाः परिणो रुद्रस्य हेतिर्वृणक्तपरित्वेषस्य धर्मदिर्घायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडया मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचरपिनागम्यभरदागहि विगिरिरविलाहित नमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रधा बाहुवस्तव हेतयः तासामीशानो भगवः पराचीनामुखागृधि सहस्राणि सहस्रसो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवासि दिगण्ठा सर्वा अधः क्षमाचराः नीलग्रीवासि दिगण्ठादिवगुं रुद्रावुपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विधिकासकपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबत जनानो ये वधां पतिरक्षय ऐलवृदायव्युधः ये तीर्थानि प्रचरन्ति सृगावन्तानि शङ्किनः य एतावन्तश्च भूयागुंसश्च दिशा रुद्रावितष्टिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वात वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्ते यो नमस्ते नो मृडयन्तु ते यन्विष्मायश्च नाद्वेष्टितं वोजम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् या रुद्राग्नो या अप्सय ओषधीषु या रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमैडम्बास्यामृत्यामर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसिरुद्रमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवों ॐ शान्तिः ॐ अग्नाविष्णो सजोषसेमावर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मा ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे ष्टानि च मे परोगंसि च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मारद्धं च मारद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सेंच मे मयश्च मे प्रियंच मे कामश्च मे सौमनसश्च मे भद्रंच मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणंच मे यंता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वंच मे महश्च मे संविच्च मे ज्ञात्रंच मे सोश्च मे प्रसोश्च मे सीरंच मे लयश्च मे अरथंच मे मृतंच मे यक्ष्मंच मे नामयच्च मे जीवातुश्च मे
దీర్ఘాయుత్వం చ మే నమిత్రం చ మే భయం చ మే సుగం చ మే శయనం చ మే సోషా చ మే సుదినం చ మే ఊర్చ మే సునృతా చ మే పయశ్చ మే రసశ్చ మే ఘృతం చ మే మధు చ మే సగ్ధిశ్చ మే సపీటిశ్చ మే కృషిశ్చ మే వృష్టిశ్చ మే జైత్రం చ మా ఔద్భిద్యం చ మే రయిశ్చ మే రాయశ్చ మే పుష్టం చ మే పుష్టిశ్చ మే విభు చ మే ప్రభు చ మే బహు చ మే భూయశ్చ మే పూర్ణం చ మే పూర్ణతరం చ మే క్షితిశ్చ మే కూయవాశ్చ మేన్నం చ మే క్షుచ్ఛ మే వ్రేహయశ్చ మే యవాశ్చ మే మాషాశ్చ మే తిలాశ్చ మే ముద్గాశ్చ మే ఖల్వాశ్చ మే గోధుమాశ్చ మే మసురాశ్చ మే ప్రియంగవశ్చ మే నవశ్చ మే శ్యామకాశ్చ మే నీవారాశ్చ మే ఐష్మాచ మే మృత్తికాచ మే గిరయశ్చ మే పర్వతాశ్చ మే శిఖటాశ్చ మే వనస్పతయశ్చ మే హిరణ్యం చ మే యశ్చ మే शीसंच मे त्रपश्च मे श्यामंच मे लोहंच मे अग्निश्च आपश्च मे वीरुधश्च मवौषधयश्च मे कृष्णपच्यंच मे कृष्णपच्यंच मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तंच मे वित्तिश्च मे भूतंच मे भूतिश्च वसुच मे वसतिश्च मे कर्म च मे सिक्तिश्च मे ध्वश्च मयेमश्च मैतिश्च मे गतिश्च मे अग्निश्च मैन्द्रश्च मे सोमश्च मैन्द्रश्च मे सविता च मैन्द्रश्च मे सरस्वती च मैन्द्रश्च मे पूषा च मैन्द्रश्च मे बृहस्पतिश्च मे मित्रश्च मैन्द्रश्च मे वरुणश्च मैन्द्रश्च मे त्वष्टा च मैन्द्रश्च मे दाता च मैन्द्रश्च मे विष्णुश्च मैन्द्रश्च मे स्मिनो च मैन्द्रश्च मे मरुतश्च मैन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मैन्द्रश्च मे अन्तरिक्षं च मैन्द्रश्च मे द्यौश्च मैन्द्रश्च मे दिशश्च मैन्द्रश्च मे मूर्धा च मैन्द्रश्च मे प्रजापतिश्च मैन्द्रश्च मे अगुंसश्च मे रश्मिश्च मेदाभ्यश्च मेधिपतिश्च मौभागुंसश्च मे अन्तर्यामश्च मैन्द्रवायश्च मैत्रा वरुणश्च माश्विनश्च मे प्रतिप्रष्टानश्च मे शुक्रश्च मे मन्थीच ग्रेणश्च मे वैश्वदेवस्य मे ध्रुवश्च मे वैश्वानरश्च ऋतुग्रहाश्च मेति ग्राह्याश्च इन्द्राग्नश्च मे वैश्वदेवस्य मे मरुत्वतीयाश्च मे माहेन्द्रश्च आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाट्नीवतश्च मे आर्योजनश्च मे इद्धुमश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे सृचश्च मे जमसाश्च मे ग्रावानश्च मे स्वरवश्च मे उपरवाश्च मे दिशवने च मे द्रोणकलशश्च मे वायुयान च मे पोतभृच्च माधवनीयश्च माग्निद्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाश्च मे पचताश्च मे वभृतश्च मे सुगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरी रङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तां मृक्ष मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतं च मे होरात्रयो आर्वृष्ट्या बृहद्रधन्तरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवी च मे दित्यवाच्च मे दित्यौहि पंचाविश्च मे पंजाबी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक्ष मे तुर्योहि च मे पष्ठवाच्च मे पष्टौहि च म उक्षा च मे वशा च म रषभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पता चक्षुर्यज्ञेन कल्पता गुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशत् त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशति द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चाभिजश्च सवश्च मूर्धा च विष्णुयश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुग्धा मदानिशंसिषद्विश्वे देव सूक्तवाच पृथिवीमातर्मायुगं धेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं
एभ्यो वाचमुद्यासकं सस्रोषेण्या मनुष्येभ्यस्तम्मा देवा वन्तु सभायै पितरोऽनुपदन्तु ॐ शान्तिः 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 ॐ तच्छंयारावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं छिन्नो अस्त्वद्विपदे सिञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विस्फता वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽज्यायागस्य पुरुषः पादो अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदयित्पुरुषः पादो अस्यः भवात्मनः ततो विश्वन्यक्रामतो शासनानशने अभि तस्माद् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमधोपरः यत्पुरुषेण अभिषा देवा यज्ञपतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मशरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवाय यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं वरीष्य प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद् यज्ञात् सर्वभूतः संभृतं वृषराज्यं पशोगस्तागश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्माद् यज्ञात् सर्वभूतः रजस्सामानि जज्ञिरे छिन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्माजायन्त एके च भयाततः गावोः जज्ञिरे तस्मात् तस्माज्जातः जावयः यत्पुरुषं यदरुः कदिदाव्यकल्पयन् मुखं किमस्य कौ बाहु कावूरो पादा उच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यकृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते दाता पुरस्ताज्यमदा जहार शक्रप्रविद्वान् प्रतिशस्यतस्रः तमेवं विद्वान् अमृतयः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूत पृथिव्ये अय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं इन्द्रियङ्गामश्वं पुरुषाणः अश्वपूर्वां रथमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषतां कांसोस्फितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नत मे गृहात् गन्धद्वारान्दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं मनसः काममाकोटिं वाचः सत्यमसीमहि पशूनागं रूपमन्नस्य मयि श्रीश्रयितायशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं
आपसृजन्त सिद्धानि चिक्लीटवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेद ममावह आर्द्रां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां यस्यां हिरण्यं प्रभो रङ्गावो दास्य ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु शान्तिः ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्म त्वं साक्षादात्मासि नित्यम् अर्धं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवपश्चात् आटो अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोद्धात् अवाधरात् आटो सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मय त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञान सर्वं जगदिदं तत्त्व जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वा सूर्यस्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अध्येन्द्र लसितं तारेण ऊर्ध्वं एतत्त्वमनुस्वरूपं ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्य बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशी विद्या गणकऋषि नित्युद्गायत्री चण्डः श्रीमहागणपतिर्दि ओं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदहस्तैर्बिभ्राणं रक्तं लम्बोदरं सर्पकन्नकं रक्तवासुतं रक्तगन्धान् लिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं दृष्ट्यादौ प्रकृतेः पुरुषात् परं एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमः गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय नाशिने सुरसुताय श्रीवरदमूर्तये नमो नमः ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्धं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानम् अवशिष्यम् अवपश्चात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोद्धात् अवाधरात् सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्व जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तद अनुस्वारः परतरः अध्येन्द्ररचितं तारेण ऊर्ध्वं एतत्त्वमनुस्वरूपं ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्य आन्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशी
गणकऋषिये निचुर्गायत्री चन्द्रः श्रीमहागणपतिर्देवता ओं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषिकध्वजं तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धां लिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परं एवं ध्यायति यो नित्यं स योगी योगिनां नमः व्रातपतये नमः गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय ऐकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो ओं नम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं त्वं साक्षादात्मासि नित्यं वरतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोध्वात्तात् अवधरात्तात् सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयः विज्ञानं सर्वं जगदिदं तत्त्वा जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रं ब्रह्म भूर्भुवस्सु वरां गणारीन् पूर्वमुच्चार्य वर्णारीन् तदनन्तरमनुस्वार परतरः अध्ययन रसितं तारेण रुद्धं जयतत्वमनुस्वरूपं ककार पूर्वरू ककार मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशी गणकऋषिये नित्युद्गायत्री चण्डः श्रीमहागणपतिर्देवता वहं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदमहस्तैर्बिभ्रां रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धां रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमः व्रातपतये नमः गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय ऐकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो ओं नम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं त्वमानन्दमयस्त्वं ब्रह्ममया त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेषि सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितः त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा ब्रह्म भूर्भुवस्सु वरं गणारीन् पूर्वमुच्चार्य वर्णारीन् तदनन्तरमनुस्वारतरः अध्ययनरसितं तारेण रुद्धं एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकार मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणकऋषिये नित्युद्गायत्री चण्डः श्रीमहागणपतिर्देवता ओं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदमहस्तैर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धां लिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनः
नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओं नम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्म त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात् अवप्रस्तात् अवतरातात् अवदक्षिणातात् अवचोद्ध्वातात् अवधरातात् सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्म त्वमानन्दमयस्त्वं ब्रह्ममया त्वं सच्चिदानन्दादियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदेन त्वत्तो जायते सर्वं जगदेन त्वत्तस्तिष्ठति सर्वं जगदेन त्वयिलयिमेष्यति सर्वं जगदेन त्वयि प्रचेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं ब्रह्म भूर्भुवस्वरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अध्येन्दुलसितं तारेण रुद्धं एतत्त्वमनुस्व गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशी विद्या गणकऋषिः गायत्री श्रीमहादेवतावं गणपतये नमः एकदण्डाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदमस्तेर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं सर्पकन्नकं रक्तवाससं रक्तगन्धां लिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं जीवं ध्यायति यो नित्यं स योगी योगी नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो ओं नम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्म त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवोत्तरातात् अवधरातात् अवचोद्ध्वातात् सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदेन त्वत्तो जायते सर्वं जगदेन त्वत्तस्तिष्ठति सर्वं जगदेन त्वयिलयिमेष्यति सर्वं जगदेन त्वयि प्रचेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अध्येन्द्र दारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्य बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशी विद्या गणकऋषिः गायत्री छन्दः श्रीमहागणपतिर्देवता ओं गणपतये एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदमस्तेर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं सर्पकन्नकं रक्तवाससं रक्तगन्धान् रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं देवं ध्यायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओं नम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्म त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानमः अवपश्चातात् अवप्रस्तात् अवतरातात् अवदक्षिणातात् अवचोद्ध्वातात् अवधरातात् सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदेन त्वत्तो सर्वं जगदेन त्वत्तस्तिष्ठति सर्वं जगदेन त्वयिलयिमेष्यति सर्वं जगदेन त्वयि प्रचेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रय त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्य
చంద్రమాస్వం బ్రహ్మ భూర్భువస్వరాంగణారీన్ పూర్వముచ్చార్య వర్ణారీన్ తదనంతరం అనుస్వార పరతర అధ్యేంద్రసితంతారేణ రుద్ధం ఏతత్వమనుస్వర గగార పూర్వ రూపం అకార మధ్యమ రూపం అనుస్వారస్యాంత్య రూపం బిందురుత్తర రూపం నాదస్సంధానం సంహితా సంధి गणेशी विद्या कनक ऋषि निशुष गायत्री चंदा श्री महागणपति देवता ओं गंगणपतये एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणो रथं च वर्धमास्तेर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं सर्पकर्णकं रक्तवाससं रक्तगन्धां लिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं एवं ध्यायति यो नित्यं स योगी योगी नमः व्रातपतये नमः गणपतये नमः प्रमदपतये नमस्ते लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुराय श्रीवरदमूर्तये नमो नमः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि अर्धं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानम् अवशिष्यम् अवपश्चातात् अवप्रस्तात् अवोत्तरात् अवदक्षिणात् अवचोद्ध्वातात् अवाधरात् सर्वथा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात् द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्म त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदेन तत्त्वं जायते सर्वं जगदेन तत्त्वस्तिष्ठति सर्वं जगदेन तैलैमेष्यति सर्वं जगदेन तै प्रचेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रय त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अध्येन्द्रलसितं रुद्धम् एतत्त्वमनुस्वरूप गारपूर्वरूपम् अकार मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तर रूपं नादस्संधानं संहिता संधि सैषा गणेशी विद्या कनक ऋषि गायत्री श्री महागणपति देवता गंगणपतये नमः एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणो रथं च वर्धमास्तेर्बिभ्राणं मूषिकं रक्तं लम्बोदरं सर्पकर्णकं रक्तवाससं रक्तगन्धां लिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः परं एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमः व्रातपतये नमः गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्धं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवानुजानम् अवशिष्यम् अवपश्चातात् अवप्रस्तात् अवोत्तरात् अवदक्षिणातात् अवचोद्ध्वातात् अवधरातात् सर्वथा मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात् द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदेन तत्त्वं जायते सर्वं जगदेन तत्त्वं सर्वं जगदेन तैलैमेष्यति सर्वं जगदेन तै प्रचेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुव गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अध्येन्द्रलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान् बिन्दुरुत्तररूपं नादस्सन्धानं संहिता संधिः सैषा गणेशी विद्या कनक ऋषि नित्यं गायत्री चन्दा श्री महागणपति देवता गंगणपतये नमः एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणो रथं च वर्धमास्तेर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं सर्पकर्णकं रक्तवाससं रक्तगन्धां लिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं एवं ध्यायति यो नित्यं स योगी योगी नमः व्रातपतये नमः गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये
ఓం లం నమస్తే గణపతయే త్వమేవ ప్రత్యక్షం తత్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వం కల్విదం బ్రహ్మ త్వం సాక్షాదాత్మాసి నిత్యం అర్థం వచ్మే సత్యం వచ్మే అవత్వమాం అవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానుజానమోసి అవ పశ్చాత్త అటు అవ పురస్తాత్ అవోత్తరాత అటు అవ దక్షిణాత అటు అవ చోద్ధాత అటు అవధరాత అటు సర్వతా మాం పాయి పాయి आतो त्वं वाङ्मयस्त्वं जन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानं सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रज्येति त्वं भूमिरापो नलो निलो त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अध्येन्द्ररचितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्व अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशी विद्या गणकऋषिः नित्युद्गायत्री श्रीमहागणपतिदेवता गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारेण अधञ्जवरदं हस्तैर्बिभ्राणं मोषिकं रक्तं लम्बोदरं सोर्पकर्णकं रक्तवाससं रक्तगन्धानुत्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो अवराटपतये नमो गणपतये नमो प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय शिवसुताय ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्य अर्धं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवानुचारम् अवशिष्यम् अवपश्चात् आतो अवपुरस्तात् आतो अवोत्तरात् आतो अवदक्षिणात् अवचोद्धात् आतो अवधरात् आतो सर्वदा मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्मय त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानं सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रज्येति त्वं भूमिरापो नलो निलो त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरां गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतु अध्येन्द्रलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्य बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशी विद्या गणकऋषिः नित्युद्गायत्री श्रीमहागणपतिर्देवता गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् आदो एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणो रथं च वरदहस्तैर्बिभ्राणं मूषिकध्वजो रक्तं लम्बोदरं सोर्पकर्णकौ रक्तगन्धानुलिप्ताङ्गौ रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते अस्तु श्री वरदमूर्तये ओं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तन् येषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्ददातु ॐ शान्तिः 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 पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचिकं शमयितो अन्तरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं शुचिकं शमयितो द्यौ शान्ता सारित्येन शान्ता सामे शान्ता शुचिकं शमयितो पृथिवी शान्तिरन्तरिक्षकं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिः
चंद्रमास्यांतिर्नक्षत्राणि स्यांतिर्वोषधयस्यांतिरवनस्पतयस्यांतिर्गौस्यांतिरश्वस्यांतिपुरुषस्यांतिर्ब्रह्मस्यांतिर्ब्राह्मणस्यांतिस्यांतिर्मे अस्तु शान्तिः ये हस्रीश्च ह्रीश्च धृतिश्च तपा मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैना चेतनिमोत्तिष्ठन्तमनोत्तिष्ठन्तमागुश्रीश्च ह्रीश्च धृतिश्च तपा मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषोः उदायुषा स्वायुषो दोषधीनागुं रसेनोत्पर्जन्यस्य सुष्पेनोदष्टामृतागुम् अनो तच्छक्षर्देवहितं पुरस्तात् शुक्रमुच्चरतो पश्येम शरदस्यतं जीवेम शरदस्यतं नन्दाम शरदस्यतं मोदाम शरदस्यतं भवाम शरदस्यतं शृणुवाम शरदस्यतं प्रभ्रवाम शरदस्यतं मजीदास्याम शरदस्यतं ज्योक्ष सूर्यं दृशे य उदगान् महतोर्नवा आज विभ्राजमानः शरीरस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन् मनसा पुनातो ब्रह्मणश्चोतन्यसि ब्रह्मण आनीष्ठ ब्रह्मण आवपनमसि धारितेयं ब्रह्मणामहि धारितमेनेन महदन्तरिक्ष दिवन्दाधार पृथिवीगुं सदेवं धारयानि मामद्वेदो विश्वसतो मेधा मनीषे माविशतागुं समीची भूतस्य भव्यस्यावरुध्यै सर्वमायुरयानि सर्वमायुरयानि आभिर्गीर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रार्जासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्मतन्नो महासीत् ओम शांति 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 ओम संतासिंचामि ईजुषा प्रजामा यद्धरञ्च ओम शांति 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 ओम तच्छंयारावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगात् भेषजं शन्नो अस्त्वद्विपदे सिंचतुष्पदे ओम शांति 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 ओम शन्नो मित्रस्य वरुणः शन्नो भवत्वर्यमा शन्न इंद्र बृहस्पतिः शन्नो विष्णुरुक्रमः नमः ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतो तद्वक्तारमवतो अवतु माम् अवतु वक्तारम् ओम शांति शांति शान्तिः ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शान्तिः ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शान्तिः ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शान्तिः आभिर्गीर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्पतन्नो माहासीत् ओम शांति शांति शान्तिः वामदेवाय नमः विजयगणपतिस्वामिने नमः स्नानं समर्पयामि वस्त्रार्धम् अक्षतान् समर्पयामि श्रेष्ठाय नमः परिमलगन्धान् धारयामि कलविकरणाय नमः इत्यक्षतान् समर्पयामि बलविकरणाय नमः धवलाक्षतान् समर्पयामि पुष्पाणि समर्पयामि दूर्वायुग्मं समर्पयामि ओम एकदन्ताय नमः ओम सुमुखाय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम गणाधिपाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम भालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः
ఓం కుమారగురవే నమః. శ్రీ విజయగణపతిస్వామినే నమః. బలవికరణాయ నమః. సమర్పయామి. బలాయ నమః. బలప్రమధనాయ నమః. ధూపదీపానంతరం శుద్ధాచమనీయం సమర్పయామి. సర్వభూతదమనాయ నమః. చంద్రమా మనసో జాతః చక్షో సూర్యో అజాయత ముఖాదింద్రశ్చాగ్నిశ్చ ప్రాణాద్వాయురజాయత. మధ్యే మధ్యే పానీయం సమర్పయామి. ఉత్తరాపాసనం సమర్పయామి. తాంబూలం సమర్పయామి. తాంబూలచర్వణానంతరం దాచమనీయం సమర్పయామి. అఘోరేభ్యః అఘోరేభ్యో ఠగోరేభ్యో ఇదమాసాం విచక్షణం హవిరాసంజుహోతన యస్య భాంతిరస్వయో యస్య కేతవః యస్యేమా విశ్వా భువనాని సర్వా సకృత్తికాభిరభిసంవసానః అగ్నిర్నో దేవస్వభితే దధాతు ప్రజాపతే రోహిణీ వేటుపత్ని విశ్వరూపా బృహతి చిత్రభానుః సానా యజ్ఞస్య సువితే దధాతు యథా జీవేమ శరదస్తవీరాः రోహిణీ దేవ్యురగాత్ పురస్తాత్ విశ్వారూపాని ప్రతిమోదమానా ప్రజాపతిగం అభిషావర్ధయంతి ప్రియా దేవానాముపయాతు యజ్ఞం. ఓం అఘోరేభ్యః ఏభ్యో ఠగోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः. వేదాహమేదం పురుషం మహాంతం ఆదిత్యవర్ణం తమసస్తు పారే సర్వాణి రూపాణి విజిత్య ధీరః నామాని కృత్వా చ విరాజం చ అభిశ్రీర్యాచనా గృహే లక్ష్మీరాష్ట్రస్య యా ముఖే తయా మాసగుం సృజామసి. సంతత శ్రీరస్తు సమస్త సన్మంగళాని భవంతు. నిత్యశ్రీరస్తు నిత్యమంగళాని భవంతు. శ్రీ విజయగణపతి స్వామి నిర్మః. సర్వాపరాధ క్షమార్థం కర్పూరానంద నీరాజనం దర్శయామి. నీరాజనాంతరం ఓం హరణమ పార్వతీసుతయే. ఓం సుముఖస్యైకదంతశ్చ కపిలో గజగన్ లంబోదరశ్చ వికటో విఘ్నరాజో గణాధిపః ధూమకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజాననః వక్రతుండ సోర్పకర్ణ హేరంబస్కందపూర్వజः తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతిః ప్రచోదయాత్. నమో వ్రాతపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తే అస్తు లంబోదరాయైకదం విఘ్న వినాశినే శివసుతాయ శ్రీవరదమూర్తయే నమో నమః. శ్రీ విజయ గణపతి స్వామినే నమః. తవ పాదారవిందయోః సువర్ణ దివ్య మంత్రపుష్పాంజలిం సమర్పయామి. యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే. పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవః. త్రాహి మాం కృపయా దేవా శరణాగతవత్సలా. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ.
तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिप श्री महागणाधिपतये नमः आत्मप्रदक्षिण नमस्कारान् समर्पयामि श्री महागणाधिपतये नमः पुनः पूजांगत्वेन छत्रमाच्छादयामि चामराभ्यां वीजयामि नृत्यं दर्शयामि गीतं श्रावयामि